श्री गुरुभ्यो नमः। महाभाष्ये पस्पशाह्निकं पठन्तः स्मः। तत्र वर्णोपदेशाधिकरणं व्याकरणशास्त्रस्य अष्टाध्याय्याः आरम्भे अयुवुन् ऋळुक् इति वर्णाः उपदिष्टाः। किमर्थं वर्णाः उपदिश्यन्ते? उपदेशः नाम उच्चारणं। वर्णाः उच्चार्यन्ते इत्युक्ते माहेश्वरसूत्राणि उच्चार्यन्ते। किमर्थं सूत्रेषु वर्णाः एव सन्ति? एवञ्च अन्यत् किमपि विधेयं नास्ति तैः सूत्रैः। किमर्थं वर्णानाम् उपदेशः उच्चारणम् इति प्रश्नः। तत्र वृत्तिसमवायार्थः उपदेशः इति अनुबन्धकरणार्थश्च इति इष्टबुद्ध्यर्थश्च इति उपदेशफलत्वेन एतत् वार्तिकत्रयम् अवतारितम्। इतः पूर्वम् उक्तं व्याकरणसूत्रेषु प्रत्याहाराः प्रयुज्यन्ते। प्रत्याहारैः वर्णाः बोध्यन्ते। एवञ्च येन येन प्रत्याहारेण ये प्रत्ययाः बोध्यन्ते इति तत्तत् वर्णज्ञानार्थं केन केन प्रत्याहारेण के वर्णाः बोध्यन्ते इति तज्ज्ञानार्थं तेषां वर्णानां सन्निवेशः आनुपूर्वी आवश्यकी विद्यते। आनुपूर्वी ज्ञानम् आवश्यकं विद्यते। अतः तदर्थम् उपदेशः इति प्रथमम् उक्तम्। एवञ्च तदानीमेव सन्निवेशज्ञानं भवति। तेन किं भवति इति प्रश्ने एवञ्च सन्निवेशज्ञानम् एकं सन्निवेशं बोधयितुं वर्णानाम् उपदेशः कृतः। किञ्च अनुबन्धः अपेक्ष्यते। अनुबन्धानाम् आसञ्जनं कदा सम्भवति इत्युक्ते यदि वर्णाः उपदिश्यन्ते तदानीमेव अनुबन्धान् तावत् योजयितुं शक्नोति। अयुवु इति उच्चारणं कृत्वा एव नकारं योजयितुं शक्नोति। एवञ्च अयुवुन् इति नकारे योजिते एव अण् इति प्रत्याहारम् उत्पादयितुं शक्नोति इति तत्र अनुबन्धकरणार्थमपि वर्णानाम् उपदेशः। अनुबन्धकरणार्थमपि वर्णानाम् उपदेशः क्रियते। तत्र समवायार्थमपि वर्णानाम् उपदेशः। एवञ्च वर्णानां सन्निवेशः अनुबन्धः इति मिलित्वा किं फलं भवति इति पृष्टे प्रत्याहारकरणं तयोः फलं। तदानीमेव प्रत्याहारेण एते वर्णाः प्रत्याहारं कर्तुम् अनुबन्धः आवश्यकः। प्रत्याहारे कृते तादृशप्रत्याहारेण एते एव वर्णाः बोध्यन्ते इति ज्ञानं तावत् इत्युक्ते वर्णानाम् आनुपूर्वीज्ञानेन एवं भवति इति सिद्धम्। प्रत्याहारः किमर्थः इति पृष्टे तत्र वृत्त्यर्थः इति उक्तम्। इत्युक्ते शास्त्रेषु सुलभतया प्रवृत्त्यर्थम् इति तदुक्तम्। किञ्च यदि माहेश्वरसूत्रेषु वर्णाः उपदिश्यन्ते तदानीमेव एते वर्णाः मम इष्टाः इति इष्टान् वर्णान् बोधयितुं शक्नुयात् इति तदपि फलत्वेन उक्तम्। इष्टबुद्ध्यर्थश्च वर्णानाम् उपदेशः। इष्टान् वर्णान् बोध्स्यामहे इत्युक्ते इष्टान् वर्णान् बोधयिष्यामहे। बोध्स्यामहे इति निज्रहितः प्रयोगः। बोधयिष्यामहे इति वस्तुतः निजन्तार्थे एव सः निज्रहितः प्रयुज्यते। एवञ्च अन्तर्भावित ण्यन्तः इति उच्यते। इष्टान् वर्णान् बोध्स्यामहे। इष्टान् वर्णान् इत्युक्ते एते एव वर्णाः मम इष्टाः इति बोधयितुमेव वर्णाः उपदिश्यन्ते इति उक्तम्। न हि अनुपदिश्य वर्णान् इष्टाः वर्णाः शक्याः विज्ञातुमित्यस्य विज्ञापयितुम् इत्यर्थः। वर्णानाम् उच्चारणं कृत्वा एव एते वर्णाः मम इष्टाः इति बोधयितुं शक्नुमः। अतः यदि एते वर्णाः इष्टाः इति बोधयितुम् इच्छामः तर्हि ते वर्णाः मुखतः वक्तव्याः एव। अत एव मया उक्तम् इति तथा उक्तम्। तदनन्तरं पृष्टं यदि इष्टानां वर्णानां बोधनाय एव उच्चारणं क्रियते तर्हि तत्र इष्टाः अपि बहवः वर्णाः त्यक्ताः किल।
तद्विषये किं वा उत्तरम् इत्युक्ते ये वर्णाः उपदिष्टाः ते इष्टाः इत्युक्ते तत्र अनुपदिष्टाः वर्णाः अनिष्टाः इति सिद्ध्येत्। परन्तु अनुपदिष्टाः अपि केचन वर्णाः अस्माकं शास्त्रे इष्टाः किल, तेषां ग्रहणार्थं कः उपायः अस्ति? पुनः एकवारं वदामि, किमर्थं वर्णानाम् उपदेशः इति प्रश्नः। तदानीं तृतीयम् उत्तरम् इष्टान् वर्णान् इष्टबुद्ध्यर्थश्च इति। इष्टान् एते वर्णाः इष्टाः इति बोधयितुमेव मया अयुवुण् इति उपदेशः कृतः इति। तर्हि तत्र उपदेशे ये वर्णाः न सन्ति ते न इष्टाः इति सिद्ध्येत्। परन्तु उपदेशे यद्यपि केचन वर्णाः न सन्ति तथापि अन्ये केचन इष्टाः सन्ति, तेषां ग्रहणार्थं कश्चन उपायः कर्तव्यः किल इति पृच्छति। इष्टबुद्ध्यर्थश्च इति चेत् उदात्त अनुदात्त स्वरित अनुनासिक दीर्घ प्लुतानाम् अपि उपदेशः, एतेषामपि उपदेशः कर्तव्यः। किं कारणम्? एते अपि इष्टाः। अयून् इत्य केवलम् अकारं स्वीकुर्मः उदाहरणार्थम् अ इति अस्ति, परन्तु न केवलं सः अकारः, तदपेक्षया उदात्तः अकारः अस्ति, अनुदात्तः अकारः, स्वरितः अकारः, अनुनासिकः। अत्र विद्यमानः माहेश्वरसूत्रे विद्यमानः अननुनासिकः इति स्वीक्रियताम्। अनुनासिकः अपि इष्टः। अत्र ह्रस्वः अस्ति, दीर्घः अकारः, प्लुतः, एतादृश वस्तुतः इति वक्तव्यं तत्र 18 अकाराणां मध्ये केवलं एका एव व्यक्तिः तत्र उपदिष्टा भवितुम् अर्हति। एवञ्च अवशिष्टाः 17 अकाराः यद्यपि इष्टाः तथापि न उपदिष्टाः इति कारणात् तेषां ग्रहणार्थं त्वया किमुक्तं? माहेश्वरसूत्रस्य उपदेशः तावत् एते इष्टाः इति। तर्हि इष्टाः अन्ये त्यक्ताः, तेषाम् उपदेशार्थम् उपायः अस्ति वा तव हस्ते इति पृच्छति। इष्टबुद्ध्यर्थश्च इति चेत् उदात्तानुदात्त स्वरितानुनासिक दीर्घप्लुतानामप्युपदेशः। वार्तिकमेतत् भाष्यम्। इष्टबुद्ध्यर्थश्च इति चेत् उदात्त अनुदात्त स्वरित अनुनासिक दीर्घप्लुतानामपि उपदेशः कर्तव्यः। एवञ्च माहेश्वरसूत्रे एकः अकारः उपदिष्टः, अन्ये 17 अकाराः मम इष्टाः, तेषाम् उपदेशार्थम् इत्युक्ते तेषामपि उच्चारणं उपदेशः नाम उच्चारणं, तेषामपि उच्चारणं कुत्रापि कर्तव्यं किल 17 अकाराणाम्। एवमेव इकारविषये, एवमेव उकारविषये, सर्वत्र इत्युक्ते माहेश्वरसूत्रे ये न उच्चरिताः परन्तु अवशिष्टाः ये इष्टाः तेषां ग्रहणार्थम् अन्यत्र उच्चारणं कर्तव्यं किल, कुत्रापि उच्चरितं वा इति प्रश्नः। एवं गुणाः अपि हि वर्णाः इष्यन्ते इति। तदानीम् उत्तरम् आकृत्योपदेशात् सिद्धं। वयं तत्र अयून् इत्यत्र अ इति अकारव्यक्तिः उपदिश्यते, अकारव्यक्तिः उच्चार्यते इति नैव स्वीक्रियताम्, अपि तु अ इत्यनेन अत्वजातिः उपदिश्यते इति एवं स्वीकरोतु। अत्वजातिः उपदिश्यते इति यदि स्वीकुर्मः तर्हि अत्वजातिविशिष्टानां सर्वासामपि व्यक्तीनां ग्रहणं सिद्ध्यति। एवञ्च अ इत्यनेन अवर्णजातिः उपदिश्यते इति यदि स्वीकुर्मः तर्हि अवर्णजातिविशिष्टाः सर्वाः अपि व्यक्तयः इत्युक्ते इतः पूर्वम् उदात्त अनुदात्त इति प्रश्नः कृतः किल, ते सर्वेपि वर्णाः गृहीताः भवेयुः, तर्हि तेपि मया उच्चरिताः इव, अतः तेषामपि इष्टत्वं, तेपि वर्णाः इष्टाः इति सिद्ध्यति। अतः आकृत्योपदेशः अयून् इत्यत्र आ इति व्यक्तिः न, अपि तु अवर्ण अत्वजातिः उपदिश्यते, इत्वजातिः उच्चार्यते, उत्वजातिः उच्चार्यते इति एवं स्वीकुर्मः। आकृत्योपदेशात् सिद्धं, सर्वेषां ग्रहणं सिद्धम्। आकृत्योपदेशात् सिद्धमेतत्। अवर्णाकृतिः उपदिष्टा, अवर्ण आकृतिः नाम जातिः, अवर्णाकृतिः उपदिष्टा, सर्वम् अवर्णकुलम् इत्युक्ते सर्वमपि अवर्णसमूहं ग्रहीष्यति। एवञ्च तथा इवर्णाकृतिः तथा उवर्णाकृतिः इति। तदा समाप्तं। तदानीं वदति ननु आ इति यदि अत्वजातिः उपदिश्यते इति यदि स्वीकुर्मः
तत्रापि अन्यः दोषः। कः दोषः इत्युक्ते तत्र 18 इकाराः सन्ति इति वयं जानीमः। तत्र ह्रस्वः दीर्घः प्लुतः इति प्रथमं 3 भेदाः, तदनन्तरम् एकैकस्यापि उदात्तः अनुदात्तः स्वरितः इति पुनः 3 भेदाः, तदनन्तरं तावत् अनुनासिकः इति तत्र भेदद्वयं, तर्हि मिलित्वा 18 अकाराः इति अस्माभिः श्रुतं। परन्तु न केवलम् 18 अकाराः सन्ति लोके, इतोपि अन्ये 12 अकाराः इत्युक्ते दुष्टाः अकाराः एव 12 सन्ति। तर्हि एते 18 अकाराः अन्ये दुष्टाः 12 अकाराः मिलित्वा अन्ततो गत्वा 30 अकाराः सन्ति। तर्हि अत्वजातिः अयुन् इत्यत्र अत्वजातिः उपदिश्यते इति यदि स्वीकुर्मः तर्हि अत्वजातिः न केवलम् 18 अकारव्यक्तिषु अस्ति अपितु 12 अकारेषु अपि अस्ति। तर्हि आकृत्युपदेशात् सर्वम् अवर्णकुलं ग्रहीष्यति इत्युक्ते अनिष्टानां 12 अकाराणामपि ग्रहणं भवति। तर्हि अयुवुन् इत्यत्र पाणिनिः अ इति कथनेन इति उपदेशेन 30 अपि अवर्णान् सः उपदिशति इति फलति। तर्हि व्याकरणशास्त्रे दुष्टानाम् अपि 12 अकाराणां ग्रहणं प्राप्तिः स्यात्। तर्हि दुष्टानाम् अपि अवर्णानां प्रयोगः साधुः इति अनिष्टम् आप्नोति। अतः तदर्थं किं कर्तव्यम् इति पुनः विचारः। आकृत्युपदेशात् सिद्धम् इति चेत् संवृतादीनां प्रतिषेधः इत्युक्ते संवृतादयः दोषाः प्राप्नुवन्ति। इदानीं ते दोषाः आकृत्युपदेशात् सिद्धमिति चेत् संवृतादीनां प्रतिषेधो वक्तव्यः। संवृतादयः अकाराः के पुनः संवृतादयः इति संवृतः कलः ध्मातः एणीकृतः अम्बूकृतः अर्धकः ग्रस्तः निरस्तः प्रगीतः उपगीतः क्षुण्णः रोमशः इति एवं 12 दुष्ट अकाराः एवं इकारविषये उकारविषयेपि सर्वत्र अस्ति। एवं 12 दुष्ट अकाराः। अन्योपि पाठः अस्ति। अन्येन प्रकारेण 12 दुष्टवर्णाः उच्यन्ते। अपरः आह ग्रस्तं निरस्तम् अवलम्बितं निर्हतम् अम्बूकृतं ध्मातमथो विकम्पितं संदष्टमेणीकृतमर्धकं द्रुतं विकीर्णमेताः स्वरदोषभावनाः इति। तत्र यदा जात्युपदेशः इति स्वीकुर्मः तर्हि हयवरट् इत्यतः आरभ्य व्यञ्जनवर्णाः उपदिश्यन्ते। तत्रापि यु इत्युक्ते इदानीं इष्टः यकारः अनिष्टः यकारः। ह इत्युक्ते तत्रापि इष्टः हकारः अनिष्टः इत्युक्ते दुष्टः अकारः इति स्वरविषयेपि व्यञ्जनविषयेपि दोषाः बहवः सन्ति। एवञ्च दुष्टाः व्यञ्जनवर्णाः अपि बहवः सन्ति। जातिः उपदिश्यते यदि स्वीकुर्मः तर्हि दुष्टानामपि व्यञ्जनानां ग्रहणं भवति। यथा वा जात्युपदेशस्वीकारेण इष्टानां प्राप्तिः तथा अनिष्टानामपि प्राप्तिः भवति। अतः अनिष्टानां वर्णानां तत्र निवृत्तये कश्चन उपायः कर्तव्यः इति पृच्छति। तत्र संवृतः कलः ध्मातः इति एते दोषाः। एतेषां कः अर्थः इति तावत् व्याख्यादिषु स्पष्टं विद्यते। तदनन्तरं नैषदोषः सत्यम्। आकृत्युपदेशः इति स्वीकारेण यथा वा इष्टाः वर्णाः प्राप्नुवन्ति तथा अनिष्टाः अपि अनिष्टानां निवृत्त्यर्थम् एकः उपायः अस्ति। कः? गर्गादि बिदादि पाठात् संवृतादीनां निवृत्तिः भविष्यति। पश्यन्तु, अयं वर्णः इष्टः अयं वर्णः अनिष्टः इति शिष्यः कथं ज्ञातुं प्रभवति? आचार्य उच्चारण अनन्तरमेव। अ इति अयं साधुः इति अकारस्य एवमेव उच्चारणं कर्तव्यम्। एवम् उच्चरितः एव अकारः साधुः इति शिष्यः कथं ज्ञातुं प्रभवति? आचार्यस्य उच्चारण अनन्तरमेव। तर्हि इष्टानां वर्णानां ज्ञानार्थम् उच्चारणम् आवश्यकं किल? आम्। तर्हि अत्र अयुन् इत्यत्र अ इति आकृत्युपदेशस्वीकारेण यद्यपि आपाततः 30 अकाराणां प्राप्तिः अस्ति अस्माकं शास्त्रे, तथापि आचार्यः तादृश 12 अकारान् कदापि न उच्चारयति। एतान् 18 अकारान् एव उच्चारयति।
कुत्र इत्युक्ते गर्गादिगणः अस्ति, गर्गादिभ्यः यङ् इति अस्ति, तत्र बिदादिभ्यः अन्यति बिदादिगणः अस्ति। तेषु गणेषु गर्ग इत्यादीनि प्रातिपदिकानि पठति सः, बिद इत्यादीनि प्रातिपदिकानि पठति। पाठकाले गर्ग इति यदा वदति तदानीं सः दुष्ट अकारम् अथवा दुष्ट इकारं दुष्टान् वर्णान् न वदति। स्वकीयशास्त्रेभ्यः साक्षात् कथनवेलायां तत्र 18 अकारेषु अन्यतममेव अकारम् उच्चारयति। एवं विकारादिविषये 12 अकाराणां मध्ये कमपि न उच्चारयति। तेन शिष्यः किं जानाति, यद्यपि अयून् इत्यत्र आ इति आकृत्युपदेशेन 30 अकाराणां प्राप्तिः अस्ति, तथापि आचार्यः कदापि दुष्टान् वर्णान् न उच्चारयति, 18 वर्णान् एव उच्चारयति इति कारणात् एते एव इष्टाः इति तादृश उच्चारणं माहेश्वरसूत्रे न उच्चारितं, तथापि अन्यत्र उच्चारणम् उपदेशः कृतः इति कारणात् तेन प्रकारेण इष्टानां वर्णानां ज्ञानं भवति, तद्भिन्नवर्णाः अनिष्टाः इत्यपि ज्ञानं भवति, चिन्ता मास्तु इति प्रथमं समाधानं। नैष दोषः, गर्गादिबिदादिपाठात् संवृतादीनां निवृत्तिः भविष्यति। एवं स्वतः एव एते अकाराः 18 साधवः इति ज्ञाते, अन्ये 12 अकाराः अनिष्टाः इति स्वतः तेषां निवृत्तिः भवति इति उत्तरं। तदानीं वदति न गर्गादिभ्यः अन्ये बिदादिभ्यः अन्ये इति सूत्रं विद्यते किल, तत्र गर्गादिपाठः अन्यत्र पठितः गणपाठे अस्ति, परन्तु तस्य गणपाठस्य उद्देश्यं किम् इति पृष्टे तत्र यङ् प्रत्ययः एतेभ्यः प्रातिपदिकेभ्यः एव भवेत् इति तादृश प्रातिपदिकानि ज्ञापयितुमेव सः गणः पठितः, न तु तत्र अकारादयः एते एव अकारादयः साधवः इति साधून् वर्णान् ज्ञापयितुं सः गणः न पठितः। गणपाठस्य उद्देश्यं किम् इत्युक्ते एतेभ्यः प्रातिपदिकेभ्यः परत्र एव यङ् प्रत्ययः भवति इति तज्ज्ञापयितुमेव तत् प्रातिपदिकं सः गणः पठितः, न तु इष्टवर्णान् ज्ञापयितुम्। अथवा गर्गादिभ्यः यङ् इत्युक्ते गर्ग इत्येवमादि तत्र इष्ट अकारादि एवमादि आनुपूर्वी विशिष्ट प्रातिपदिक घटित गार्ग्यादि शब्दाः एव साधवः इति तद्बोधयितुमेव एवं गणपाठः अस्ति, न तु एते वर्णाः इष्टाः इति। इत्युक्ते वर्णानाम् इष्टत्वं बोधयितुं तावत् गणपाठः न कृतः, अपि तु प्रातिपदिकज्ञानार्थमेव इति पृच्छति, आक्षेपति। अस्त्यन्यत् गर्गादिबिदादिपाठे प्रयोजनं किम् इत्युक्ते गर्गादिबिदादिपाठेन अन्यत् प्रयोजनमस्ति, तर्हि एतत् प्रयोजनं न भवति। किं तत् अन्यत् प्रयोजनं किं? समुदायानां साधुत्वं यथा स्यात्, सः समुदायः गार्ग्य इत्युक्ते गर्गादिभ्यः यङ् इति मया पठितं, तर्हि गार्ग्य इति समुदायः साधुः इत्येवं समुदायस्य साधुत्वबोधने एव तस्य तात्पर्यम्। एवम् अत्र तात्पर्यं नास्ति, अतः तत् प्रमाणत्वेन साधकत्वेन न स्वीकर्तुं शक्यते। ओ एवं वा, तर्हि एवं तर्हि 18 भिन्नां निवृत्तकलादिकाम् अवर्णस्य प्रत्यापत्तिं वक्ष्यामि। प्रत्यापत्तिः इति एकः उपायः अस्ति व्याकरणशास्त्रे। प्रत्यापत्तिः नाम एकस्य वस्तुनः तत्र उपयोगसमाप्तिकाले स्वस्य स्वरूप आपादनमेव प्रत्यापत्तिः इत्युच्यते। तत्र व्याकरणशास्त्रे अन्तिमं सूत्रमस्ति अ इति सूत्रमस्ति। तत्र व्याख्या एवमस्ति, प्रथम अकारः उद्देश्यभूतः अ इति, द्वितीय अकारः विधेयः इति, किञ्च प्रथम अकारः विवृतः, द्वितीयः अकारः संवृतः इति एवं व्याख्या अस्ति। तत्र प्रश्नः भवति, तत्र उच्चारणवेलायां ह्रस्व अकारः सदा संवृतः एव, सः कदापि विवृतः न भवति, परन्तु अस्मिन् सूत्रे विवृतस्य अकारस्य स्थाने ह्रस्वः अकारः आदेशः भवति इति अ इति सूत्रस्य अर्थः। तदानीं विवृतः इति एकः अकारः एव नास्ति,
तर्हि विवृतस्य अकारस्य स्थाने संवृतः अकारः कथं वा विधीयते अनेन सूत्रेण इति प्रश्नः। तर्हि तत् असाधु स्यात् तत् सूत्रं किञ्च अनन्वितार्थकं स्यात्। परन्तु आचार्याः इत्युक्ते आचार्यपाणिनिः कदापि एवं न कुर्वन्ति इति विचार्यमाणे किं ज्ञायते, एतावत्पर्यन्तं वस्तुतः यद्यपि ह्रस्वाकारः विवृतः तथापि एतावत्पर्यन्तम् इत्युक्ते वृद्धिरादेचिति सूत्रादारभ्य अ आ इति अन्तिमं सूत्रं ततः पूर्वतनसूत्रपर्यन्तं यः ह्रस्वः अकारः वस्तुतः संवृतः सः शास्त्रे अस्मिन् शास्त्रे विवृतत्वेन व्यवहृतः। यद्यपि सः विवृतः नास्ति तथापि विवृतत्वेन सः व्यवहृतः। पुनः लोकप्रयोगार्थं तस्य स्वरूपप्रापणाय इत्युक्ते तस्य ह्रस्वाकारस्य वास्तविकस्वरूपं किम् इति पृष्टे तत्र संवृतत्वं विधीयते, तदेव प्रत्यापत्तिः इति। एवञ्च प्रत्यापत्या किं जानीमः इति पृष्टे एतावत्पर्यन्तम् अयम् अकारः अस्मिन् शास्त्रे विवृतत्वेन आदृतः इति जानीमः। तद्वदेव अयून् इत्यत्र आ इत्युक्ते तत्र 18 इष्टानाम् अकाराणाम् अपि प्राप्तिः, 12 अनिष्टानाम् अकाराणाम् अपि प्राप्तिः इत्येतदुभयं भवति। अन्ते वयं किं कुर्मः, अ अ इति वदामः। तेन किम् इत्युक्ते तत्र अन्ते तावत् वस्तुतः 12 अकाराः अपि यदि विधीयन्ते तर्हि किं भवति, एतावत्पर्यन्तम् अस्मिन् शास्त्रे अकारः 18 अकाराः एव उपदिष्टाः। तदनन्तरं तावत् लोकप्रयोगे यथा कथञ्चित् मिलित्वा 30 अकाराणां प्रयोगः यथा प्रयोगम् अस्तु, यथा व्यवहारम् अस्तु इति प्रत्यापत्तिं कुर्मः। कुत्र, शास्त्रस्य अन्ते कुर्मः। तेन ज्ञातुं प्रभवामः एतावत्पर्यन्तम् 18 भेदभिन्नानाम् अकाराणामेव उपयोगः शास्त्रे आसीत् इति ज्ञातुं प्रभवामः। एवं तर्हि 18 भिन्नाम् उपदेश व्याकरणशास्त्रे 18 भिन्नां निवृत्तकलादिकाम् इत्युक्ते कलादिदोषरहिताः 18 अकाराः एव एतावत्पर्यन्तम् उपयुक्ताः। निवृत्तकलादिकाम् अवर्णस्य प्रत्यापत्तिम् एवञ्च तथा अवर्णस्य प्रत्यापत्तिं वक्ष्यामि, अन्ते वदामि इत्युक्ते अ अ इतिवत् इ इ उ उ इत्येवं रीत्या बहूनि सूत्राणि कर्तव्यानि। किञ्च तेषां सूत्राणाम् अर्थः अपि एतादृशरीत्या वर्णनीयः इति वदति। तथा वयं कुर्मः। एवञ्च इदं द्वितीयं समाधानं। तत्र वदति सा तर्हि वक्तव्या इत्युक्ते ननु इदानीं तथा सूत्रं किमपि नास्ति। अ आ इति एकमेव सूत्रमस्ति, तस्यापि अन्यथा अर्थवर्णनमस्ति। त्वया तावत् इ इ उ उ इत्येवं बहु सूत्रं कर्तव्यं किल, तद्गौरवं किल इति पृच्छति। सा तर्हि वक्तव्या। तर्हि एवं वा, तर्हि अन्यत् किञ्चित् समाधानमस्ति वा इत्युक्ते एकं लिङ्गं कुर्मः। इदानीम् अ इत्युक्ते जातिः उपदिश्यते, तर्हि यथा वा 18 अकाराः एवं 12 अनिष्टाः अकाराः अपि प्राप्ताः किल। ते तावत् प्राप्ताः तथैव भवन्तु, परन्तु तैः अनिष्ट अकारैः प्राप्तैः, अकारः इति मया उच्यते, इकारादिविषये अपि एवमेव, किञ्चित् कार्यं साधयित्वा अन्ते तेषां तावत् त्यागं कुर्मः, तान् त्यजामः इति। कथम् इत्युक्ते इदानीं दुष्टम् कल इति दोषदुष्टः एकः अकारः अस्ति। तादृश अकारस्य उपयोगं कुर्मः अस्माकं शास्त्रे। कुत्र इत्युक्ते इदानीं शीङ् स्वप्ने इति अस्ति। शीङ् इत्यस्य ङकारः, शी इत्येव धातुः, ङकारः अनुबन्धः तत्र आयोज्यते। एवञ्च अनुबन्धः ङकारः, तस्य आयोजनं, तस्य इत्संज्ञाकरणं, तदनन्तरं तस्य लोपः, तदनन्तरं शी इत्यस्य ङित्वम् इति व्यवहारः, तदनन्तरम् अनुदात्तङित आत्मनेपदम् इति सः धातुः आत्मनेपदी इति कथनम्। एवं क्लेशः अस्ति किल, तन्मास्तु। इदानीं तस्य स्थाने शी इत्यस्य समीपे तावत् कल इति दोषदुष्टः अकारः पठ्यतां, शी अ इत्येवं रीत्या पठ्यतां। तर्हि कलदोषदुष्ट अकारविशिष्टः धातुः आत्मनेपदम् इत्येवं रीत्या नूतनं सूत्रं कुर्मः। इत्युक्ते ये अकारादयः दुष्टाः प्राप्ताः तैः अपि किञ्चित् कार्यं साधयित्वा तदनन्तरं किं कुर्मः, तेषां स्वतः एव तेषां निवृत्तिः भवति। तथा कुर्मः। लिङ्गार्था तु प्रत्यापत्तिः, लिङ्गार्था सा तर्हि भवति। सा
सा प्रत्यापत्तिः लिङ्गार्था भवति इत्युक्ते लिङ्गं नाम चिह्नं कलादिदोष दुष्ट अकारादि विशिष्ट वर्ण विशिष्ट धातुः चेत् एवं एतादृशः धातुः चेत् आत्मनेपदी एतादृशः धातुः चेत् परस्मैपदी इत्येवं वदामः तत्तर्हि वक्तव्यं तदपि कर्तव्यं किल एवञ्च दोषः गौरवम् इति वदति यदप्युच्यते अथवैतरिः अनेकम् अनुबन्धशतं नोच्चार्यम् इत्संज्ञापि च न वक्तव्या लोपश्च न वक्तव्यः यद् अनुबन्धैः क्रियते तत् कलादिभिः करिष्यते इति त्वया तदुक्तं किमुक्तम् इदानीम् अनुबन्धशतम् अस्माभिः उच्चार्यते तदनन्तरं तेषां सर्वेषाम् इत्संज्ञा क्रियते तदनन्तरं तेषां लोपः क्रियते अनुबन्धैः यद्यत् क्रियते तत्सर्वं कलादिभिः अपि वयं कर्तुं शक्नुमः अतः आ इति अवर्ण अत्वजातिः उपदिश्यते कलादीनां प्राप्तिः प्राप्तानां प्रयोगः तदनन्तरं तेषां तैः एव उपयोगः क्रियते तदनन्तरं तेषां स्वतः निवृत्तिः भवति इति उच्यते किल तत् सिद्ध्यति तेन लाघवमेव परन्तु अपाणिनीयं भवति आचार्यपाणिनिना तादृशमार्गः न उपात्तः यद्यप्येतदुच्यते अथवैतरिः अनेकम् अनुबन्धशतं नोच्चार्यम् इत्संज्ञा च न वक्तव्या लोपश्च न वक्तव्यः यद् अनुबन्धशतैः क्रियते तत् कलादिभिः करिष्यते इति सिद्ध्यत्येतत् साधु एव अपाणिनीयं तु भवति यद्यपि अस्मिन् पक्षे लाघवमस्ति तथापि अपाणिनीयत्वदोषः अस्ति इति सोऽपि पक्षः त्यज्यताम् एवञ्च यथान्यासमेव अस्तु एवञ्च यथा वा ये अनुबन्धाः उच्चरिताः ते एव सन्तु ननु चोक्तम् आकृत्युपदेशनं तत्र दोषः विद्यते किल आकृत्युपदेशात् सिद्धमिति चेत् संवृतादीनां प्रतिषेधः आकृत्युपदेशः इति पक्षे संवृतादयः दुष्टाकाराः प्राप्नुवन्ति तेषां निवृत्तये प्रतिषेधवाक्यं कर्तव्यमिति ननु तस्य परिहारम् उक्तवान् परिहृतमेतत् गर्गादिविदादिपाठात् संवृतादीनां निवृत्तिः भविष्यति इति एवञ्च आचार्यः पाणिनिः शिष्येभ्यः गर्गादिगणपठिता प्रातिपदिकानि यदा पठति तदानीं पठनवेलायामेव सः शुद्धान् इत्युक्ते 18 अकारविशिष्टान् एव पठति इति तेनैव तेषां निवृत्तिः भवति इति ननु अन्यत् गर्गादिविदादिपाठे प्रयोजनमित्युक्तं गर्गादीनां पाठे अन्यत् प्रयोजनमस्ति किं समुदायानां साधुत्वं यथा स्यात् इति तथा तस्य प्रत्याख्यानं कृतं किल इति चेत् ननु एकस्य एव फलद्वयं भवतु नाम एवं तर्हि उभयमनेन क्रियते पाठश्चैव विशेष्यते कलादयश्च निवर्त्यन्ते एवञ्च आचार्यः गार्ग्य इत्यादि शब्दाः एव साधवः इत्यपि बोधयति तत्र ये वर्णाः उपदिष्टाः ते एव साधवः ते एव इष्टाः इत्यपि बोधयति कथं पुनः एकेन यत्नेन उभयं लभ्यमित्याह द्विगताः अपि हेतवः भवन्ति तद्यथा आम्राश्च सिक्ताः पितरश्च प्रीणिताः तर्पणं करोति आम्रवृक्षस्य समीपे पितरश्च प्रीणिताः भवन्ति आम्राश्च सिक्ताः वाक्यानि अपि दृष्टानि भवन्ति इदानीं श्वेतो धावति इत्युक्ते श्वा इतः धावति इत्यपि अर्थप्रतीतिः श्वेतः धावति इत्यपि अर्थप्रतीतिः अलम्बुसानां याता इत्यत्रापि एवं भवति अथवा तदनन्तरं पृच्छति क्व इमे संवृतादयः एतेषां संवृतादीनां दोषाणां प्राप्तिः कदा भवति इत्युक्ते आगमेषु आगमाः अपि शुद्धाः पठ्यन्ते विकाराः आदेशेषु आदेशाः अपि शुद्धाः पठ्यन्ते प्रत्ययेषु प्रत्ययाः अपि शुद्धाः पठ्यन्ते धातुषु धातवः अपि शुद्धाः पठ्यन्ते प्रातिपदिकानि अपि शुद्धानि पठ्यन्ते तर्हि अग्रहणानि प्रातिपदिकानि यानि प्रातिपदिकानि न निर्दिष्टानि तेषां विषये इत्युक्ते तेषां विषये उपदेशः साक्षात् उच्चारणं कर्तव्यमेव एतेषामपि स्वरवर्ण अनुपूर्वीज्ञानार्थम् इत्युक्ते व्याकरणशास्त्रे यानि यानि प्रातिपदिकानि न सन्ति तेषाम् उच्चारणम् आचार्यः कुर्यादेव शशः शशः मा भूत् पलाशः पलाशः मा भूत् इति तदर्थम् उच्चारणम् आवश्यकं मञ्चकः मञ्चकः मा भूत् अतः एतेषाम् अगृहीतप्रातिपदिकानां विषये एव उच्चारणम् आवश्यकम् आगमाश्च विकाराश्च प्राप्ताः प्रत्ययाः सहधातुभिः उच्चार्यन्ते ततः तेषु नेमे प्राप्ताः कलादयः अतः यद्यपि तत्र जातिपक्षः जातिः उपदिश्यते तथापि एतेषां प्राप्तानां संवृतादीनां स्वतः एव निवृत्तिः भवति उपदेशात् यत्र यत्र प्राप्तिः तत्र सर्वत्र उच्चारणेन एव तेषां निवृत्तिः भवति अगृहीतप्रातिपदिकविषये एव अस्माभिः श्रमः स्वीकर्तव्यः इत्युक्त्वा समापयति एतावता पस्पशाह्निकं समाप्तम् इति समापयामि। श्रीगुरुभ्यो नमः।